नमस्कारः प्रियप्रेक्षकाः। अद्य वयं मूल्यशिक्षायाः विषये परिचर्चां करिष्यामः। यदि व्याख्यानमिदं बहु दीर्घं भवति चेत् क्रमबद्धरीत्या वयम् आदौ मूल्यशिक्षायाः स्वरूपस्य विषये, ततः मूल्यशिक्षायाः आवश्यकतायाः विषये, ततः महत्त्वस्य विषये, अनन्तरं च क्षेत्राणां विषये क्रमबद्धरीत्या परिचर्चां करिष्यामः। वयं जानीमः यत् मूल्यानि वस्तुतः मानवव्यवहारस्य निर्धारकतत्त्वानि भवन्ति। अर्थात् मानवेन कथं प्रवर्तितव्यं, कथं नेति निर्धारणे निकषोपलायन्ते मूल्यानि। अस्माभिः सामान्यतः जीवने यस्मिन् कस्मिंश्चिदपि क्षेत्रे कार्यं क्रियते तत्र अस्माकं कार्याणां वरीयतायाः कश्चन क्रमः भवति। सा वरीयता, सः क्रमः वस्तुतः तस्य कार्यस्य कृते प्रदत्तं मूल्यमेव निर्धारयति। उदाहरणार्थम् अस्माभिः प्रातरुत्थाय आदौ दैनिकक्रिया सम्पादनीया। इत्युक्ते मानवस्य प्रथमं कार्यं भवति, दायित्वं भवति यत् प्रातः उत्थाय सः आदौ स्वच्छतां कुर्यात् आत्मनः शरीरस्य। तस्मिन् प्रसङ्गे दैनिकक्रियासु यानि कानिचन अपि कार्याणि भवन्ति तानि सर्वाण्यपि अस्माभिः करणीयानि भवन्ति। अतः एव मूल्यमित्युक्ते एकं मानकम् अस्ति, निकषवद् वर्तते, यत् निर्धारयति यत् कस्मिन् समये किं कार्यम् अस्माभिः करणीयमामश्चेत् कार्यं चलितुं शक्नोति, किन्तु भोजनं न कुर्मः चेत् कार्यं चलितुं शक्नोति किं? न। अतः कर्तव्यम् अधुना अनिवार्यं वर्तते। भोजनम् आदौ द्वितीये स्थाने समागच्छति भ्रमणं। तर्हि कर्तव्यम् अकर्तव्यं वा इति यत् निश्चिनोति तदेव अत्र मूल्यनाम्ना ज्ञायते। मानवः स्वानुभवाधारेण केषाञ्चन सामान्यसिद्धान्तानां निर्माणं करोति। ये सिद्धान्ताः तस्य व्यवहारस्य पथप्रदर्शकाः भवन्ति, व्यवहारं निर्धारयन्ति, निर्दिशन्ति चापि। इमे सामान्यसिद्धान्ताः एव जीवनमूल्यानि इत्यभिधीयन्ते। मानवेन वस्तुतः स्वस्य जीवने किमपि लक्ष्यं निर्धारितं भवति। तस्य लक्ष्यस्य प्राप्तिनिमित्तं सः यदा अग्रसरो भवति तदा सः केषाञ्चन सिद्धान्तानां निर्माणं करोति। यत् मया इदं लक्ष्यं प्राप्तव्यम्, अतः एतानि कार्याणि मया सम्पादनीयानि। तानि कार्याणि सः स्वस्य निर्धारितेन सिद्धान्तेन एव करोति। स्वस्य निर्धारितस्य सिद्धान्तस्य अनुरूपमेव करोति। तदेव अत्र लिखितं यत् सामान्यतः ये सिद्धान्ताः मानवैः निर्धारिताः ते सिद्धान्ताः एव तस्य जनस्य कृते जीवनमूल्यानि इति उक्तं। कश्चन वस्तुनः कृते अधिकं महत्त्वं ददाति, तस्य सिद्धान्तः पृथक् भवति। कश्चन भोगविलासस्य कृते अधिकं महत्त्वं ददाति, कश्चन विद्यायै अधिकं महत्त्वं ददाति, कश्चन वस्तुतः धननिमित्तम् अधिकं महत्त्वं ददाति। तत् यथा यथा अस्माभिः यस्मै वस्तुनः कृते तत्र निर्धारणं कुर्मः, क्रमः निर्धारयामः, तदनुरूपमेव अस्माकं सिद्धान्ताः वस्तुतः भवन्ति। आदौ अध्ययनम् अनिवार्यम् अथवा उपस्थितिः अनिवार्या इत्थं। तर्हि अध्ययनम् अनिवार्यं चेत् अस्माभिः प्रतिनित्यं गन्तव्यमेव भवति, समयेनैव प्राप्तव्यं भवति कक्षायां।
केवलम् उपस्थितिः अनिवार्या तावदेव अस्माकं सिद्धान्तः वर्तते चेत् कदापि कालांशस्य मध्ये कालांशस्य आदौ अन्ते वा कथमपि प्राप्तव्यं येन उपस्थितिः स्यात्। अध्ययनेन वस्तुतः तत्र बहु किमपि तस्य जनस्य यः अध्ययनं महत्त्वं न ददाति तस्य लाभः अथवा हानि नैव जायते। इत्थं वक्तुं शक्नुमः यत् मूल्यानि कर्तव्यम् अकर्तव्यं वा इत्यत्र निर्धारकवत् कार्यं कुर्वन्ति। यस्मै वस्तुनः अधिकं मूल्यं दद्मः सः अस्माकं जीवनस्य कृते महत्त्वपूर्णं भवति, अतः तस्य कृते मूल्यमपि अधिकं भवति। यस्य वस्तुनः कृते मूल्यम् अल्पं दद्मः तस्य बहु किमपि आवश्यकता तस्मिन् समये न भवति इति वक्तुं शक्नुमः। अग्रे पुनः अस्मिन् सन्दर्भे वस्तुतः मूल्यानि मानवस्य कृते दर्पणस्वरूपाणि भवन्ति। जीवने मूल्यानां तात्पर्यमस्ति कोऽपि जनः मानसिकस्तरे कस्मैचित् सिद्धान्ताय कियत् महत्त्वं ददाति तदेव मूल्यम्। अर्थात् जीवने सुयोग्य नागरिकत्वेन जीवनं यापनीयं। तर्हि समाजे अस्माकं सुयोग्यता कीदृशी भवेत्? किं वयं धनसम्पन्नाः वैभवसम्पन्नाः स्मः तदा एव अस्माकम् उत्कृष्टता भवितुमर्हति? यः एतादृशं लक्ष्यं मनसि निर्धारयति मानसिकस्तरे सः वस्तुतः धन सम्बन्धी वैभवविलासाय अधिकं महत्त्वं ददाति। तस्य कृते मूल्यं तदेव वर्तते। कश्चन मानवः यदि केवलं सम्माननं वाञ्छति चेत् तस्य जनस्य जीवनं वस्तुतः समाजाय भवति। समाजस्य हितनिमित्तं सः सर्वदा संलग्नो दृश्यते। भारतीय परम्परानुसारं यदि पश्यामश्चेत् ज्ञानप्रकाशे कृतेच्छा तुष्टिर्लाभप्राप्तिश्च मूल्यानि इत्यभिधीयन्ते। भारतीयमतानुसारं जीवनस्य लक्ष्यमेव मूल्यानि कथ्यन्ते। मूल्यानि इत्युक्ते वस्तुतः जीवनम् अस्माकं सफलं स्यात् तदेव मूल्यं वर्तते। तर्हि अस्माकं आत्मनि वस्तुतः उत्कृष्टता स्यात्, स्वजीवने उत्कृष्टता स्यात्, कार्यपद्धतौ उत्कृष्टता स्यात्, समाजे प्रतिष्ठा स्यात् इत्यादीनि एव भारतीयसन्दर्भे मूल्यानि सन्ति। मूल्यनिमित्तं वस्तुतः मनुः वदति धृतिः क्षमा दमोस्तेयं शौचमिन्द्रियनिग्रहः धीर्विद्या सत्यमक्रोधो दशकं धर्मलक्षणम्। धर्मे धारणात् धर्मः इति वयं जानीमः। तर्हि वयं येन अस्माकं वस्तुतः परिचयः भवति मिलति, यत् वयं आवरणरूपेण धारयामः तदेव धर्मः, तदेव मूल्यानि। तर्हि मनुः वदति धृतिः क्षमा दमोस्तेयं शौचम् इन्द्रियनिग्रहः धीः विद्या सत्यम् अक्रोधः इत्यादिकं दशकं धर्मलक्षणं वर्तते। एतानि लक्षणानि यस्मिन् मानवे सन्ति सः मानवः मूल्ययुक्तः वर्तते, सः मूल्यवान्, तस्य जीवनं वर्तते। इतोपि भारतीयपरम्परानुसारं पश्यामश्चेत् सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। इदं मूल्यं वर्तते। वस्तुतः भारतीया या संस्कृतिः वर्तते सा संस्कृतिः विश्वस्य कल्याणं वाञ्छति। समाजे सर्वेषां जनानां कृते कल्याणं वाञ्छति एषा संस्कृतिः। अतः एव वदामः सर्वे सुखिनः भवन्तु, सर्वे निरामयाः सन्तु, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग्। कश्चनपि जनः दुःखेन आर्तः न स्यात् अस्मिन् समाजे, अपि तु सर्वेपि सुखार्ताः भवेयुः इति भारतीयसंस्कृतेः मूल्यम् उत्कृष्टतमं वर्तते। इतोपि उक्तं वृत्तं यत्नेन संरक्ष्य। अस्माभिः उक्तं यत् मूल्यानि वस्तुतः अत्र वृत्तं वर्तते। वृत्तम् इत्युक्ते जीवनचरितमेव मूल्यम्। इतः पूर्वमपि अस्माभिः पठितं यत् मानवीयजीवनमेव अत्र मूल्यं, तदेव वृत्तं, जीवनवृत्तम्। उक्तं शास्त्रेषु वृत्तं यत्नेन संरक्षेत् वित्तमेति च याति च
अक्षीणो वित्ततः क्षीणो वित्ततस्तु हतो हतः। अतः जीवने यानि वस्तूनि प्राप्तानि तानि सर्वाण्यपि कालेन पुनः गमिष्यन्त्येव। यानि यस्य उत्पत्तिः सञ्जाता सः तु नष्टोऽपि भविष्यत्येव। वस्तु स्यात्, जीवनं स्यात्, मानवः स्यात् अथवा विलासभोगादीनां वस्तूनि स्युः, सर्वाण्यपि वस्तूनि पुनः गमिष्यन्त्येव। चिरस्थायित्वं कस्यापि नास्ति। अतः वित्तं तु गच्छति आगच्छति। वित्तं यदि नष्टमपि भवति तर्हि बहु किमपि न गतं, किन्तु अस्माभिः वृत्तं यत्नेन संरक्षणीयं। वृत्तं यदि गच्छति चेत् सर्वमपि गच्छति। एतानि उत्कृष्टतमानि मूल्यानि सन्ति भारतीयज्ञानपरम्परायां। यदि पाश्चात्यदृष्ट्या पश्यामश्चेत् वस्तुतः ऑक्सफोर्ड विश्वविद्यालयेन निर्मिते शब्दकोशे उक्तं यत् मूल्यमित्युक्ते महता उपयोगिता वाञ्छनीयतादीनां गुणानाम् उपरि आधारिता मान्यता। अर्थात यस्मै संदर्भाय यस्य कस्यचित् वस्तुनः कृते वयं महत्तां प्रदर्शयामः तदेव मूल्यं। यथा आपणेषु वस्तूनि आनेतुं गच्छामः, यस्य वस्तुनः वस्तुतः सत्रं चलति तानि वस्तूनि वस्तुतः अल्पमूल्येन लभ्यन्ते। यस्य सत्रं गच्छन् भवति तानि वस्तूनि महर्गाणि लभ्यन्ते, अधिकमूल्येन लभ्यन्ते। अर्थात् यो उपयोगिता वर्तते, आवश्यकता वर्तते, उपलब्धता नास्ति वस्तुनः चेत् तत्र तस्य कृते मूल्यानि अधिकानि भवन्ति। अतः महत्ता उपयोगिता पुनः वाञ्छनीयादीनां गुणानाम् उपरि आधारिता मान्यता एव मूल्यं वर्तते। प्रायशः वयं यदा पर्वोत्सवाः समागच्छन्ति तदा पश्यामः यत् किमपि विशिष्टं फलं कस्मिंश्चित् पर्वोत्सवे अपेक्षते चेत् तस्य फलस्य मूल्यम् अधिकं वर्धते। किमर्थं? यतोहि उपयोगिता वर्तते, सर्वेषां कृते वाञ्छनीयता वर्तते, महत्ता अपि वर्तते यत् उत्सवेऽस्मिन् इदं फलम् अनिवार्यत्वेन योजनीयम्, अतः तस्य मूल्यम् अधिकं भवति। इत्थमेव आल्पोर्ट् महोदयः निगदति यत् मूल्यानि मानवविश्वासाः भवन्ति येन मानवाः आनुपूर्वेण कार्याणि सम्पादयन्ति। यानी अर्थात यस्य वस्तुनः कृते वयम् अधिकं मूल्यं दद्मः तत् आदौ कुर्मः। यथा अस्माभिः निर्धारितं यत् शैत्यकालः वर्तते तर्हि भ्रमणमपि भोजनमपि किम् अत्र वस्तुतः अधिकम् अनिवार्यं वर्तते। आनुपूर्व्यता कस्य वर्तते? तर्हि आदौ भोजनम् अनन्तरं भ्रमणं। यतोहि शास्त्रेषु उक्तं शतं विहाय भोक्तव्यम्। अत एव आनुपूर्वेण कार्यं सम्पादयितुं यः वस्तुतः यत् मानकं वर्तते तद् मानकम् एव, सः विश्वासः एव, मानवीयविश्वासः एव मूल्यमिति वक्तुं शक्नुमः। इत्थम् अद्य वयं मूल्यस्य स्वरूपं दृष्टं। पुनः इतः अग्रे मूल्यशिक्षायाः अधुना अर्थः, आवश्यकता इत्यस्मिन् सन्दर्भे परिचर्चां करिष्यामः। धन्यवादः सर्वेभ्यः।